अग्ने सत्वं नो अग्ने त्वमग्ने हयासि प्रजापदे इमं जीवेभ्य परिधिं ददामि मयीषां नो गादपरो अर्धमेतद् सदं जीवन्तु शरद पुरुषीः धीरो मृत्युं ददतां पर्वतेन इष्टेभ्य स्वाहा वसदनिष्टेभ्य स्वाहा वेदसं दुरिष्यै स्वाहा निष्कृत्यै स्वाहा दौराद्यै स्वाहा दैवीभ्यस्तनूभ्य स्वाहा ऋत्वै स्वाहा समृद्ध्यै स्वाहा यद इन्द्र भयामहे ततो नो अभयं हृदे भगवञ्चग्धीरभयन्नयिहूर्दये विविद्विषो विमृतो जहि स्वस्तिदा विशस्पतिः रुद्रः विमृतोपसि वृषेन्द्रपुरयेदुनः स्वस्तिदा अभयं नरः आभिर्गीर्भिर्यतो नभूनम् आप्याय हरिवो वर्धमानः यदा स्तोतृभ्यो बहि गोत्रारुजासि भूयिष्ठभाजो अदते स्याम अनाज्ञातं यदाज्ञातं हृद्निर्यज्ञश्च क्रियते हृदये मितु अग्ने तदस्य कल्पय त्वगुं गिवेतयता ततं पुरुषसंविदो यज्ञः यज्ञः पुरुषसंविदः अग्ने तदस्य कल्पय त्वगुं गिवेतयता ततं यद्भागात्र मनसा दीनदक्षान यज्ञस्य मन्वेति मर्दासः अग्निष्टदो दोतारुदविद्विजानन् यजिष्ठो देवागुं धृतुषो यजामि यजाति यद्देवा देवहेडनं देवा स चकुर्मा वयम् आदित्या तस्मामु मामुञ्जत हृदस्यद्देन मामुमामुत देवाजीवनकाम्या शुध्यते वाजानृतभूतिम अग्निर्मा तस्मादेन सह आर्गपत्यप्रमुञ्चतु दुरितायानि च मम करोतु मामनेन ऋतेन द्यावा पृथिवी ऋतेन त्वं सरस्वती ऋधां मामुञ्चदाङ्गशः यदन्यङ्कृतमारिम सदसजाद सगुं साधुतवा जामि सगुं साध ज्योयस सगुं साधुतवा कनीयसः अनाज्ञानं देवकृतं यतेनः तस्माद्वमस्माञ्जातवेदो मुमुक्ते यद्वाचां यन्मनसा बाहुभ्यां भूरुभ्यामामिष्टवत् पद्भ्यां शिस्न्यये यदनुदं च कुर्मा वयम् अग्निर्मा तस्मादेन सह यद्दस्ताभ्या चकराकिल्बिषाणि अक्षाणां भग्नोमुपजिघ्नमानः दुरेपस्या च राष्ट्रमुञ्च तान्यप्सरसावनु वनुदद्दामृदानि आदीन्यनृणं यदहं चकार यद्वादास्त्य संजकार जनेभ्यः अग्निर्मा तस्मादेन सह यन्मयि माता गर्भे असति येन चकार यत्पिता अग्निर्मा तस्मादेन सह यदा बिवेश मातरं पितरं पुत्रप्रमोदितो यदन् नयन् अगेगुंसितो पितरो मया तत् तदग्ने नृणो भवामि यदन्तरिक्षं पृथिवीमुदध्याम यन्मातरं पितरं वा जिगुंसत्सिम अग्निर्मा तस्मादेन सह यदाससा निशसां यत्पराससा यदेन च कुर्मा नूतनं यत्पुराणम् अग्निर्मा तस्मादेन सह अधिरामामि दुरिदं यतेनः जहामि रिप्रं परमे सदस्ते यत्र यन्ति सुहृदो नापि दुष्कृतः तमोरोहामि सुहृदां नु लोकं चित्रे यत्र देवा अमृतदैतदेनः त्रितयेनं मनुष्येषु मामृजे ततो मा अन्यदि किञ्चित्।